भवन्तु पापानि भवन्तु पापानि कथं तु निष्कृते कथं तु निष्कृते कृतेऽपि भो कृतेऽपि भो दण्ड नमस्ति पण्डिताः दण्ड नमस्ति पण्डिताः न निष्कृतिः किं न निष्कृतिः किं विदिता भवादृशां विदिता भवादृशाम् इति प्रभो त्वत्पुरुषा बभाषिरे त्वत्पुरुषा बभाषिरे. Now again let us repeat. भवन्तु पापानि भवन्तु पापानि कथं तु निष्कृते कथं तु निष्कृते कृतेऽपि भो कृतेऽपि भो दण्ड नमस्ति पण्डिताः दण्ड नमस्ति पण्डिताः न निष्कृतिः किं न निष्कृतिः किं विदिता भवादृशां विदिता भवादृशाम् इति प्रभो त्वत्पुरुषा बभाषिरे त्वत्पुरुषा बभाषिरे. Now let us sing line by line slowly. भवन्तु पापानि कथं तु निष्कृते भवन्तु पापानि कथं तु निष्कृते कृतेऽपि भो दण्ड नमस्ति पण्डिताः कृतेऽपि भो दण्ड नमस्ति पण्डिताः न निष्कृतिः किं विदिता भवादृशां न निष्कृतिः किं विदिता भवादृशाम् इति प्रभो त्वत्पुरुषा बभाषिरे इति प्रभो त्वत्पुरुषा बभाषिरे. Now again let us sing line by line slowly. भवन्तु पापानि कथं तु निष्कृते भवन्तु पापानि कथं तु निष्कृते कृतेऽपि भो दण्ड नमस्ति पण्डिताः कृतेऽपि भो दण्ड नमस्ति पण्डिताः न निष्कृतिः किं विदिता भवादृशां न निष्कृतिः किं विदिता भवादृशाम् इति प्रभो त्वत्पुरुषा बभाषिरे इति प्रभो त्वत्पुरुषा बभाषिरे. Now let us sing the full sloka slowly. भवन्तु पापानि कथं तु निष्कृते कृतेऽपि भो दण्ड नमस्ति पण्डिताः न निष्कृतिः किं विदिता भवादृशाम् इति प्रभो त्वत्पुरुषा बभाषिरे. Now again let us repeat the full sloka. भवन्तु पापानि कथं तु निष्कृते कृतेऽपि भो दण्ड नमस्ति पण्डिताः न निष्कृतिः किं विदिता भवादृशाम् इति प्रभो त्वत्पुरुषा बभाषिरे. And now let us practice how we should sing in the Parayanams. This version will be little bit faster, okay? भवन्तु पापानि कथं तु निष्कृते
कृतेऽपि भो दण्डनमस्ति पण्डिताः न निष्कृतिः किं विदिता भवादृशाम् इति प्रभो त्वत्पुरुषा बभाषिरे। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। गुरुवायूरप्पा शरणम्।